कान्तिलहरे आनन्दसन्दायिनी एलालितनीलकुन्तलधरां नीलोत्पलाभां शुकां कोलोरात्रिनिवासिनीं भगवतीं ध्यायामि मूकाम्बिकां बालादित्यनिभाननां त्रिनयनां बालेन्दुना भूषितां नीलाकारसुकेशिनीं सुललितां नित्यान्नदानप्रदां शङ्खं चक्रगणाभयां सदधतीं सारस्वतार्थप्रदां तां बालां त्रिपुरीं शिवेन सहितां ध्यायामि मूकाम्बिकां मध्याह्नार्कसहस्रकोटिसदृशां मायान्धकारक्षितां मध्याह्नादिविवर्जितां मदकरीं मारेण संसेवितां शोलम्बाशकपालपुस्तकधरां सुप्तार्थविज्ञानदां तां बालां त्रिपुरीं शिवेन सहितां ध्यायामि मूकाम्बिकां सन्ध्यारागसमाननां त्रिनयनां सन्मासनैः पूजितां चक्राक्षाभयकम्बिशोभितकरां प्रारम्भवेणीयुताम् एषत्फुल्लसुकेतकीतलसंभ्यार्जितां हृद्वयां तां बालां त्रिपुरीं शिवेन सहितां ध्यायामि मूकाम्बिकां चन्द्रादित्यसमानकुण्डलधरां चन्द्रार्ककोटिप्रभां चन्द्रार्काग्निविलोचनां शशिमुखीं इन्द्रादिसंसेवितां मन्द्राद्यन्तकुरन्त्रयागभजितां चिन्ताकुलध्वंसिनी मन्दाराधिवने स्थितां मणिमयीं ध्यायामि मूकाम्बिकां कल्याणीं कमलेक्षणां निरवधिं मन्दारुचिन्तामणिं कल्याणाचलसंस्थितां घनकृपां मायां महावैष्णवीं कल्यां कम्बुदर्शनं भयहरां शम्भुप्रियां कामदां कल्याणीं त्रिपुरीं शिवेन सहितां ध्यायामि मूकाम्बिकां कालाम्भोदरकुन्तलां चितमुखां कर्पूरवीटीयुतां कर्णालम्बितहेयकुण्डधरां माणिक्यकाञ्चीधरां कैवल्यैकपरायणां कलिमलप्रध्वंसिनीं कामदां कल्याणीं त्रिपुरीं शिवेन सहितां ध्यायामि मूकाम्बिकां नानाकान्तिविचित्रवस्त्रसहितां नानाविधैर्भूषितां नानापुष्पसुगन्धमाल्यसहितां नानाजनैः सेवितां नानावेदपुराणशास्त्रसहितां नानाकवित्वप्रदां नानारूपधरां महेशमहिषीं ध्यायामि मूकाम्बिकां राकातारकनायकोज्ज्वलमुखीं श्रीकामकाम्यप्रदां शोकारण्यधनञ्जयप्रतिनिभां कोपाटके चन्द्रिकां श्रीकान्तादिसुरार्चितां प्रियमिमां लोकावलीनाशनीं लोकानन्दकरीं नमामि शिरसां ध्यायामि मूकाम्बिकां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते कात्यायनाय विद्महे कन्याकुमारि धीमहि